संकटहर गणपतिस्तोत्रम् प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्धसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्दकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसंयम्यः पठेन्नरं न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यादिलभते विद्यां धनादिलभते धनं पुत्रादिलभते पुत्रान् मोक्षादिलभते गतिं जपेत गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशयाः शान्तिः शान्तिः शान्तिः। ॐ गं गणपताय नमः। ॐ गं गणपताय नमः। ॐ गं गणपताय नमः। ॐ गं गणपताय नमः। ॐ गं गणपताय